आदि ओम आप्याजस्व समेदते विश्वतस्व मकुष्टिजं भवावाजस्य संगठे इदं क्षीरेण स्नपयामि चंडीश्वर देवतां नमः इदं क्षीरेण स्नपयामि तधिक्रावण्णो अगारसञ्जिष्णोरश्वस्य भाजनः सुरभिरो मुखागरत्प्रण आयुगुंशितारिषतु दध्ना स्नपयामि आदधिक्राश्चपसा पञ्चगुष्टी इवद्योतितापस्कृताना सहस्रतास्तपसा प्रणक्षु मद्भातमिमावचावन्ति विक्रमसिद्योतिरसि तेजोसि देवोपस्सवितोत्पुनः पवित्रेण वसो सूर्यस्य रश्मिभिः ॐ यन्मधुनो मधव्यं परमन्नाद्यं वीर्यम् तेनाहं मधुनो मधव्येन परमेन अन्नाद्येन वीर्येण परमोन्नादो मधव्यो दानि इदं मधुना स्नपयामि स्वादुष्टवस्य दिव्याजन्मने स्वादरिन्द्राय सुहवीतुराम्ने स्वादुर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागं मदाभ्यः शर्करया स्नपयामि याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदास्तानो मुञ्चन्तवगुंहसः ओम याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदास्तानो मुञ्चन्तवगुंहसः इदं फलोदकस्नानं समर्पयामि याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदास्तानो मुञ्चन्त्वगुंहसः फलोदकेन स्नपयामि ततः शुद्धोदकस्नानं मौनिल् शुद्धोदकेन स्नपयामि ఈ బకెట్ అటు పెట్టురా ఈ బకెట్ లోపల తీసుకెళ్ళి లోపల పెట్టు ओम मापोहिष्ठामयो भवस्तानपूर्जे दधातन महेरणार्दिक्षसे यो वश्यपदमोनसस्तस्य भाजरदेहनः विशतीर्वमातरः तस्मा अरङ्गमामभोजस्य क्षयार्दिन्वथ आपो जनगथाचरः शुद्धोदकस्नानं समर्पयामि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवकुतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैशशिवतमा शिवं बभोवते धनुः शिवाशरव्याजातवतर्यानो रुद्रमृया या ते रुद्रशिवा तनुर्घोरापापकाशिनी तर्यानस्तनुवाशन्तमजागिरिशन्ताभिजागशीः यामिशङ्गिरिशन्त हस्तेऽपि वर्षस्तवे शिवाङ्गिरित्रताङ्गुरुमाहिं देः पुरुषं जगतु शिवेन वचसा त्वागिरिशाच्छापदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं समनासतु अध्यपोचदधिवक्ता प्रथमो दैव्योऽभिषकु अहीगुश्च सर्वाञ्जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुणवतबभृतमङ्गलः ये चेमागुं रुद्रापितो दक्षधृतातः त्रतो वैशागुं हेडयेमहे असौ यो वसर्पतनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदुषन्नुदः आर्यः उतैनं विश्वाभूतानि स दृष्टोमृयातिनः नमो नीलग्रीवाणितः नमः प्रमुञ्च धन्वनस्त्वम्भयोराक्षयाश्च हस्तैजपरादा भगवोपसत्यधनस्तमुदः मुखा शिवो न सुमना भव विद्यन्धनः कपर्दिनो विशल्यो बाणवागुं हुता अनेशन्नस्केशव आभुरस्य निषङ्गतिः याते हेतृमीढुष्टमहस्ते बभूव ते धनुः अयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्मान् वृणक्तु विश्वतः अथो यशिथिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्र मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्यानानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृतायोषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दय देवत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्मनां पतये नमः
नमः सहमानाय व्याधिन व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषिधिमते तस्कराणां पतये नमो नमो वञ्चते स्थायूनां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नत्कञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगनाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो एभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो भ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय नमो मीढुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशिषेनाय शूराय चावभिन्दते च नमो वर्मिने च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च सेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णे शवे चायुधिने नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूर्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गे नमः कार्त्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप